ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकं सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरी श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशर्क्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरी ऐं स्कन्धौ पातु मे देवी महात्रिभुवनेश्वरी ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयम् ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरी ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वयम् स्वाहा इति महाविद्या जानुने मे सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ ॐ ॐ चतुर्दशात्मिका विद्या पायात् बाहुत्वमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्तात् भुवनेश्वरे एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा प्रभाते पातु चामुण्डा
श्रीं क्लीं ऐं सौं स्वरूपिणी माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी निषादो पातु रुद्राणि ॐ क्लीं क्रीं सौं स्वरूपिणी निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रैं स्वरूपिणी निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्चस्तसाम्प्रतं देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्यात् गुह्यतरं परं त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतं पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतं मूलेनैव पठेत्सकृत ॐ नमः इति ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकं सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशरक्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे ऐं स्कन्धो पातु मे देवी महात्रिभुवनेश्वरे ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयं ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरे ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वजं स्वाहा इति महाविद्या जानुने मे सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात्
पादो मे भुवनेश्वरे। ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौः सौः वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी। सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ ॐ ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे। ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता। श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले। ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं। ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका। ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी। ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी। ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी। ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः। ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे। ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्तात् भुवनेश्वरे। एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा। प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी। माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी। सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी। निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी। निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी। निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी। सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी। एषा विद्या मया गुप्ता तन्त्रेभ्यश्च देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये। इति ते कथितं देवी गुह्यात् गुह्यतरं परं। त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं। ब्रह्मविद्यामयं चैव केवलं ब्रह्मस्वरूपिणी। मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं। गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति। साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत्। सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत्। गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु। शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता। शतमोष्टरं जत्वा ताद्धोमादिकं तथा। त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं। गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतम्। पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतम्। मूलेनैव पठेत्सकृत ॐ नमः इति। ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकम्। सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे। श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका। देवी षडशरक्षये पातु वदनं मुण्डभूषणा।
ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान्महेश्वरे। ऐं स्कन्धौ पातु मे देवी महात्रिभुवनेश्वरे। ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी। ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम्। ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयम्। ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम। ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी। ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता। ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु। अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरे। ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा। षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी। ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः। दुस्तरं पदं तारय तारय प्रणमद्वयम्। स्वाहा इति महाविद्या जानुने मे सदावतु। ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे। ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे। ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी। सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं ह्रीं ह्रीं। ॐ ॐ ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु। सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे। ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता। श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले। ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितम्। ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका। ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी। ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी। ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी। ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः। ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे। ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्तात् भुवनेश्वरे। एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा। प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी। माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी। सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी। निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी। निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी।
निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्च देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्याद् गुह्यतरं परं त्रैलोक्यमोहनं नाम कवचं मन्त्रविग्रहं ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुस्यात् सर्वविद्यासु ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतम् पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतं मूलेनैव पठेत्सकृत ॐ नमः इति ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकं सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशरक्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे ऐं स्कन्धौ पातु मे देवी महात्रिभुवनेश्वरे ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयम् ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरे ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वजं स्वाहा इति महाविद्या जानुने मे सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं ह्रीं ह्रीं
ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे। ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता। श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले। ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं। ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका। ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी। ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी। ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी। ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः। ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे। ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्ताद्भुवनेश्वरे। एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा। प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी। माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी। सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी। निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी। निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी। निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी। सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी। एषा विद्या मया गुप्ता तन्त्रेभ्यश्च साम्प्रतम्। देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये। इति ते कथितं देवी गुह्यात् गुह्यतरं परम्। त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहम्। ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी। मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतम्। गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति। साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत्। सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत्। गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु। शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता। शतमोष्टरं जत्वा ताद्धोमादिकं तथा। त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं। गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतम्। पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतम्। मूलेनैव पठेत्सकृत ॐ नमः इति। ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकम्। सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे। श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका। देवी षडशरक्षये पातु वदनं मुण्डभूषणा। ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे। ऐं स्कन्धो पातु मे देवी महात्रिभुवनेश्वरे। ऋङ्घण्टा मे सदा पातु देव्याकाक्षररूपिणी। ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम्।
ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनध्वजं ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरी ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वजं स्वाहा इति महाविद्या जानुने मे सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ ॐ ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्ताद्भुवनेश्वरे एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्च साम्प्रतं देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्यात् गुह्यतरं परं त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं
ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतं पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतं मूलेनैव पठेत्सकृत ॐ नमः इति ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकम् सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशरक्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे ऐं स्कन्धौ पातु मे देवी महात्रिभुवनेश्वरे ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयम् ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरे ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वयं स्वाहा इति महाविद्या जानुने मे सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले ॐ श्रीं सौं क्लीं जया पातु
यां यां हां कवचान्वितं ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्तात् भुवनेश्वरे एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्चस्तसाम्प्रतं देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्यात् गुह्यतरं परं त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं ब्रह्मविद्यामयं चैव केवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुस्यात् सर्वविद्यासु ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतम् पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतम् मूलेनैव पठेत्सकृत ॐ नमः इति ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकम् सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशऋक्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे ऐं स्कन्धौ पातु मे देवी महात्रिभुवनेश्वरे ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयम् ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता
ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरी ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायाद्मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वजं स्वाहा इति महाविद्या जानुनेमि सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ ॐ ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्ताद्भुवनेश्वरे एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्च साम्प्रतम् देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्यात् गुह्यतरं परं त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुः स्यात् सर्वविद्यासु
ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतम् पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतं मूलेनैव पठेत्सकृत ॐ नमः इति। ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकं सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशरक्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे ऐं स्कन्धो पातु मे देवी महात्रिभुवनेश्वरे ऋं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयम् ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरे ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वयं स्वाहा इति महाविद्या जानुने मे सदावतु ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ ॐ ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी ऐं क्लीं श्रीं सौ
सदा व्याम्नां कौर्यां यां नगनन्दिनी ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्तात् भुवनेश्वरे एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रैं स्वरूपिणी निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्च प्रतम् देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्यात् गुह्यतरं परं त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं ब्रह्मविद्यामयं चैव केवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्दितं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतं पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतं मूलेनैव पठेत्सकृत ॐ नमः इति ॐ ह्रीं क्लीं मे शिरः पातु श्रीं फट् पातु ललाटकं सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे श्रीं ह्रीं मे श्रुतिः पातु नमः पातु च नासिका देवी षडशरक्षये पातु वदनं मुण्डभूषणा ॐ ह्रीं श्रीं ऐं मे गलं पातु जिह्वां पायान् महेश्वरे ऐं स्कन्धो पातु मे देवी महात्रिभुवनेश्वरे ह्रूं घण्टा मे सदा पातु देव्याकाक्षररूपिणी ऐं ह्रीं श्रीं हुं तु पटः पायात् यदेष्मे भुवजस्त्वयम् ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात् भुवनेशे स्तनद्वयं ह्रां ह्रीं ऐं फट् महामाया देवीं च हृदयं मम ऐं ह्रीं श्रीं हुं तु फट् पायात् पार्श्वो कामस्वरूपिणी ॐ ऐं ह्रीं क्लीं ऐं नमः पायात् कुक्षिं महाषडशरक्षता ऐं सौं ऐं ऐं क्लीं फट् स्वाहा कटिदेशे सदावतु अष्टाक्षरी महाविद्या देवेशी भुवनेश्वरे ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा षडक्षरी महाविद्या साक्षात् ब्रह्मस्वरूपिणी
ऐं ह्रां ह्रौं ह्रूं नमो देव्यै देवी सर्वं पदं ततः दुस्तरं पदं तारय तारय प्रणमद्वजं स्वाहा इति महाविद्या जानुने मे सदावतु। ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा जङ्घेद्व्यापभुवनेश्वरे। ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात् पादो मे भुवनेश्वरे। ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी। सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं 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 ॐ चतुर्दशात्मिका विद्या पायात् बाहुतमेव तु सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे। ॐ ह्रीं श्रीं इन्द्रदिग्भागे पायान्मे चापराजिता। श्रीं ऐं ह्रीं विजया पायाद्यन्तु मग्नेदस्थले। ॐ श्रीं सौं क्लीं जया पातु यां यां मां कवचान्वितं। ह्रीं ह्रीं ऐं सौं हंसोपायां निरृतिमातु परात्मिका। ॐ ह्रीं श्रीं ह्रीं सदा पायात् पश्चिमे ब्रह्मरूपिणी। ॐ ह्रां सौं मां भयात् रक्षेत् वायव्यां मन्त्ररूपिणी। ऐं क्लीं श्रीं सौः सदा व्याम्नां कौर्यां यां नगनन्दिनी। ॐ ह्रीं श्रीं क्लीं महादेवी ईशान्यां पातु नित्यशः। ॐ ह्रीं मन्त्रमयी विद्या पायादूर्ध्वं सुरेश्वरे। ॐ ह्रीं श्रीं क्लीं ऐं मे पायात् ददस्तात् भुवनेश्वरे। एवं दशदिशो रक्षेत् सर्वमन्त्रमयो शिवा। प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी। माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी। सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी। निषादो पातु रुद्राणी। ॐ क्लीं क्रीं सौं स्वरूपिणी। निषाधे पातु ब्रह्माणि। क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी। निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी। सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी। एषा विद्या मया गुप्ता तन्त्रेभ्यश्चस्तसाम्प्रतं। देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये। इति ते कथितं देवी गुह्यात् गुह्यतरं परं। त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं। ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी। मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं। गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति। साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत्। सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत्। गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु। शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता। शतमोष्टरं जत्वा ताद्धोमादिकं तथा। त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं। गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतम्। पुष्पाञ्जल्याष्टकं दत्त्वा मूलेनैव पठेत्सकृतं।
मूलेनैव पठे सुकृत ॐ नमः इति। ॐ ह्रीं क्लीं मे शिरः पातु, श्रीं फट् पातु ललाटकम्, सिद्धपञ्चाक्षरे पायान् नेत्रे मे भुवनेश्वरे। श्रीं ह्रीं मे श्रुतिः पातु, नमः पातु च नासिका, देवी षडशर्क्षये पातु वदनं मुण्डभूषणा। ॐ ह्रीं श्रीं ऐं मे गलं पातु, जिह्वां पायान् महेश्वरे। ऐं स्कन्धौ पातु मे देवी महात्रिभुवनेश्वरे। ह्रूं घण्टा मे सदा पातु, देव्याकाक्षररूपिणी। ऐं ह्रीं श्रीं हुं तु पटः पायात्, यदेष्मे भुवजस्त्वयम्। ॐ ह्रीं श्रीं क्लीं ऐं फट् पायात्, भुवनेशे स्तनद्वयम्। ह्रां ह्रीं ऐं फट् महामाया, देवीं च हृदयं मम। ऐं ह्रीं श्रीं हुं तु फट् पायात्, पार्श्वो कामस्वरूपिणी। ॐ ऐं ह्रीं क्लीं ऐं नमः पायात्, कुक्षिं महाषडशरक्षता। ऐं सौं ऐं ऐं क्लीं फट् स्वाहा, कटिदेशे सदावतु। अष्टाक्षरी महाविद्या, देवेशी भुवनेश्वरे। ॐ ह्रीं ह्रौं ऐं मे श्रीं ह्रीं फट् पायात् मे गुह्यं स्थलं सदा। षडक्षरी महाविद्या, साक्षात् ब्रह्मस्वरूपिणी। ऐं ह्रां ह्रौं ह्रूं नमो देव्यै, देवी सर्वं पदं ततः। दुस्तरं पदं तारय तारय प्रणमद्वजम्। स्वाहा इति महाविद्या, जानुने मे सदावतु। ऐं सौं ॐ ह्रीं ऐं फट् स्वाहा, जङ्घेद्व्यापभुवनेश्वरे। ॐ ऐं ह्रीं श्रीं क्लीं ऐं फट् पायात्, पादो मे भुवनेश्वरे। ॐ ॐ ह्रीं ह्रीं श्रीं श्रीं क्लीं क्लीं ऐं ऐं सौ सौ वद वद वागदिनिति च देवी विद्याया विश्वव्यापिनी। सौः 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 ऐं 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 क्लीं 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 श्रीं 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 ह्रीं ह्रीं ह्रीं। ॐ ॐ ॐ चतुर्दशात्मिका विद्या, पायात् बाहुत्वमेव तु। सकलं सर्वभीतिभ्यः शरीरं भुवनेश्वरे। ॐ ह्रीं श्रीं इन्द्रदिग्भागे, पायान्मे चापराजिता। श्रीं ऐं ह्रीं विजया, पायाद्यन्तु मग्नेदस्थले। ॐ श्रीं सौं क्लीं जया पातु, यां यां मां कवचान्वितं। ह्रीं ह्रीं ऐं सौं हंसोपायां, निरृतिमातु परात्मिका। ॐ ह्रीं श्रीं ह्रीं सदा पायात्, पश्चिमे ब्रह्मरूपिणी। ॐ ह्रां सौं मां भयात् रक्षेत्, वायव्यां मन्त्ररूपिणी। ऐं क्लीं श्रीं सौः सदा व्याम्नां, कौर्यां यां नगनन्दिनी। ॐ ह्रीं श्रीं क्लीं महादेवी, ईशान्यां पातु नित्यशः। ॐ ह्रीं मन्त्रमयी विद्या, पायादूर्ध्वं सुरेश्वरे। ॐ ह्रीं श्रीं क्लीं ऐं मे पायात्, ददस्ताद् भुवनेश्वरे। एवं दशदिशो रक्षेत्,
सर्वमन्त्रमयो शिवा प्रभाते पातु चामुण्डा श्रीं क्लीं ऐं सौं स्वरूपिणी माध्याह्ने व्याख्यानामम्बा श्रीं ह्रीं क्लीं ऐं सौं स्वरूपिणी सायं पायादुमादेवी ऐं ह्रीं क्लीं सौं स्वरूपिणी निषादो पातु रुद्राणी ॐ क्लीं क्रीं सौं स्वरूपिणी निषाधे पातु ब्रह्माणि क्रीं ह्रूं ह्रीं ह्रीं स्वरूपिणी निशान्ते वैष्णवी पायात् दौमे ह्रीं क्लीं स्वरूपिणी सर्वकाले च मां पायात् ह्रीं श्रीं भुवनेश्वरी एषा विद्या मया गुप्ता तन्त्रेभ्यश्च साम्प्रतम् देवेशी कथितां तुभ्यं कवेच्छा तत्त्वजप्रिये इति ते कथितं देवी गुह्यात् गुह्यतरं परं त्रैलोक्यं मोहनं नाम कवचं मन्त्रविग्रहं ब्रह्मविद्यामयं चैव कैवलं ब्रह्मस्वरूपिणी मन्त्रविद्यामयी चैव कवचं बन्धनोद्यतं गुरुभ्यश्चर्षविधिवत् कवचं धारयेद्यति साधुको वै यथा ध्यानं तत्क्षणात् भैरवो भवेत् सर्वपापविनिर्मुक्त कुलकोटिसमुद्धरेत् गुरुः स्यात् सर्वविद्यासु ह्यधिकारो जपादिषु शतमाष्टोत्तरं चास्य पुरश्चर यथा स्मृता शतमोष्टरं जत्वा ताद्धोमादिकं तथा त्रैलोक्यं विचरेद्वीरो गणनाथो यथा स्वयं गद्यपद्यमयी देवी भवेद्गङ्गा प्रवाहतं पुष्पाञ्जल्याष्टकं दत्वा मूलेनैव पठेत्सकृतं मूलेनैव पठेत्सकृत ॐ नमः इति।